नमो भगवते वासुदेवाय ॐ श्रीकृष्णपरमात्मने निशमयदवाधयानवार्ता पृशमाता पशुपालबालिकाता किमिदं किमिदं कथन्निधीमा समवेदा परिदेविदान् करुणानिधिरेष नन्दसूनु कथमस्मान् विसृजेरनन्यनाथा वेदनः किमुदैवमेवमासीत् इति ता त्वल्गतमानसाभिलेव चरमप्रहरे प्रदिष्टमान सह पित्राणि निजमित्रमण्डलै च विनीनाम् शमयिष्यन् व्यमुजः सखायमेगम् अजिरा उभयामि सन्निधिम्बो भविदा साधुमयैव सङ्गमस्त्री अमृदाम्बुनिधौनिमज्जयिष्य द्रुतमित्याश्वासिदा वनितानिरीक्षमाण मृदुदर्निशि पादयन्नवाङ्गान् सबलाक्रूर यथेन निर्गतो भू अनसा बेहुलेन वल्लवाना मनसा चानुजदोधवल्मलभाना वनमात्तमृगम् विषन्न वृक्षम् समदीतो यमुना तडीमयासि नियमाय निमज्ज वारिणि त्वाम् अभिवीक्षाधरथे वि गान्धिनेय विवचोदनि किं निदं विभोस्ते ननुचित्रं त्ववलोकनं समङ्गात् पुनरेश निमज पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अरिकम्बुजदाम्बुजैस् पुरन्दं सुरसिद्धौखपरीतमानुलोके सतदा परमात्मसौख्यसिन्धु विनिमग्नप्रणुवन् प्रकार अभिलोक्य पुनच्च हर्षसिन्धो अनुवृत्या पुलगावृदोययौ किमुचीदलिमान् महाञ्जले युलोऽसौ इति चोदितेन